गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुसाक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। ओम सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलम्। ओम सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलम्। ओम सहस्रशीर्षा पुरुषः सहस्राक्षसहस्रपात् स भूमिं विश्वतो वृत्वा अत्यतिष्ठदशाङ्गुलम्। आवाहयामि सर्वस्य नित्यानन्दं महामतिं सर्वधर्मपरं नित्यं पूर्णानन्दैकविग्रहं श्रीसद्गुरुपरब्रह्मणे नमः। आवाहयामि श्रीसद्गुरुपरब्रह्मणे नमः। आवाहयामि श्रीसद्गुरुपरब्रह्मणे नमः। आवाहयामि पुरुष एवेदकं सर्वं यद्भूतं यच्चभव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति। पुरुष एवेदकं सर्वं यद्भूतं यच्चभव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति। पुरुष एवेदकं सर्वं यद्भूतं यच्चभव्यम् उतामृतत्वस्येषानः यदन्नेनातिरोहति। कल्पद्रुमूली मणिदीपमध्ये सिंहासनं स्वर्णमयं सुरत्नं विचित्रवस्त्रावृतमच्युतप्रभो गृहारश्रीधरणि समन्वित श्रीसद्गुरुपरब्रह्मणे नमः। आसनं समर्पयामि श्रीसद्गुरुपरब्रह्मणे नमः। आसनं समर्पयामि श्रीसद्गुरुपरब्रह्मणे नमः। आसनं समर्पयामि। एतावानस्य महिमा अतो जायादोऽस्य पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतन्ति। एतावानस्य महिमा अतो जायादोऽस्य पूरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यामृतन्ति। गङ्गाजलं समानीतं सुगन्धद्रव्यसंयुतं पाद्यं त्वं प्रतिगृह्णीष्व देवदेव नमोऽस्तुते। श्रीसद्गुरुपरब्रह्मणे नमः। पादयोः समर्पयामि। पाद्यं गृहाण भूस्वामि तीर्थपादयाकर विश्ववत्तर सर्वज्ञ आत्रिकामरकल्पक श्रीसद्गुरुपरब्रह्मणे नमः। पादयोः समर्पयामि। त्रिपादोर्ध्वोदैः पुरुषः पादोऽस्ति यथा भवात् पुनः ततो विश्वं यक्रामतो भाषणानशनी अभि। त्रिपादोर्ध्वोदैः पुरुषः पादोऽस्ति यथा भवात् पुनः ततो विश्वं यक्रामतो भाषणानशनी अभि। त्रिपादोर्ध्वोदैः पुरुषः पादोऽस्ति यथा भवात् पुनः ततो विश्वं यक्रामतो भाषणानशनी अभि। धर्मस्वरूपधर्मज्ञ तुलसीरामभूषण कम्बुग्रीव मया दत्तं गृहाणघ्यं नमोऽस्तुते। श्रीसद्गुरुपरब्रह्मणे नमः। हस्तयोरर्घ्यं समर्पयामि। अर्घ्यं दास्याम्यहं भक्त्या तव हस्तौ गुरुत्तमा तन्वहीत्वा महाभागा गुरुसंसारतारणं श्रीसद्गुरुपरब्रह्मणे नमः। हस्तयोरर्घ्यं समर्पयामि। तस्मात् विराजजायता विराजो अधिपूरुषः स जातो अत्यरिच्यता पश्चाद्भूमिमथो पुरः। तस्मात् विराजजायता विराजो अधिपूरुषः स जातो अत्यरिच्यता पश्चाद्भूमिमथो पुरः। तस्मात् विराजजायता विराजो अधिपूरुषः स जातो अत्यरिच्यता पश्चाद्भूमिमथो पुरः। कर्पूरवासितं तोयं सुवर्णकलशस्थितं राम्याचमनं भक्त्या देवदेव नमोऽस्तुते। श्रीसद्गुरुपरब्रह्मणे नमः। आचमनीयं समर्पयामि। ज्ञानवैराग्यसम्पन्न अवरोगैकभीषज गृहाणस्त्वं मया दत्तम् इदमाचमनीयकम्। ज्ञानवैराग्यसम्पन्न भवरोगैकभीषज गृहाणस्त्वं मया दत्तम् इदमाचमनीयकम्। श्रीसद्गुरुपरब्रह्मणे नमः। आचमनीयं समर्पयामि। यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तोऽस्यासि राज्यं ग्रीष्मैध्वस्तरथभिः। यत्पुरुषेण हविषा देवा यज्ञमतन्वता वसन्तोऽस्यासि राज्यं ग्रीष्मैध्वस्तरथभिः। यत्पुरुषेण हविषा देवा यज्ञमतन्वता
वसन्तोऽस्यासीदाज्यम् ग्रीष्मैस्मश्चरथभिः गङ्गानि पुण्यसरलैः मया नीतैः शुभावैः नापयिष्याम्यहम् हत्या प्रसन्नो भवसद्गुरु श्रीसद्गुरुपरब्रह्मणे नमः स्नानं समर्पयामि गङ्गानि पुण्यसरलैः मया नीतैः शुभावैः नापयिष्याम्यहम् हत्या प्रसन्नो भवसद्गुरु श्रीसद्गुरुपरब्रह्मणे नमः स्नानं समर्पयामि स्नानानन्तरम् आचमनीयं समर्पयामि तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्ता साध्यार्षयति तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्ता साध्यार्षयति तं यज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्ता साध्यार्षयति स्वर्णाञ्चलं चित्रविचित्रशोभितं कौशेययुग्मं परिकल्पितं मया दामोदरप्रावरणं गृहाण मायादरप्राकृतदिव्यरूप श्रीसद्गुरुपरब्रह्मणे नमः वस्त्रयुग्मं समर्पयामि श्रीसद्गुरुपरब्रह्मणे नमः वस्त्रयुग्मं समर्पयामि वस्त्रयुग्मधारणानन्तरम् आचमनीयं समर्पयामि तस्माद्यज्ञात् सर्वतः ऋजस्तामानयज्ञरे छन्दागं प्रजज्ञरे तस्मात् यजस्तस्मादजायत तस्माद्यज्ञात् सर्वतः ऋजस्तामानयज्ञरे छन्दागं प्रजज्ञरे तस्मात् यजस्तस्मादजायत तस्माद्यज्ञात् सर्वतः ऋजस्तामानयज्ञरे छन्दागं प्रजज्ञरे तस्मात् यजस्तस्मादजायत कस्तूरिका चन्दनकर्तनानि काश्मीरसंयोजितगन्धसारैः विलेपनं स्वीकुरुदेवदेव दीपोऽपि वक्षोजलेपनार्हम् श्रीसद्गुरुपरब्रह्मणे नमः गन्धं समर्पयामि चन्दनागरुकर्पूरं केसराचेर्विमिश्रितं गन्धं दास्याम्यहं नृत्य सद्गुरुसमस्वीकुरु श्रीसद्गुरुपरब्रह्मणे नमः गन्धं समर्पयामि तस्मादश्वा अजायन्त एके चोभयाततः गावोहजज्ञरे तस्मात् तस्माज्जाता अजावयः तस्मादश्वा अजायन्त एके चोभयाततः गावोहजज्ञरे तस्मात् तस्माज्जाता अजावयः तस्मादश्वा अजायन्त एके चोभयाततः गावोहजज्ञरे तस्मात् तस्माज्जाता अजावयः कर्हारैः चम्पकैर्जाति पूर्णागैर्मलिकाभिः मन्दारैः पूजयिष्यामि श्रीकुर्वाचार्यसत्तमः श्रीसद्गुरुपरब्रह्मणे नमः पुष्पैः पूजयामि श्रीसद्गुरुपरब्रह्मणे नमः पुष्पैः पूजयामि ॐ तीर्थपादाय नमः पादौ पूजयामि ॐ तीर्थपादाय नमः पादौ पूजयामि ॐ तीर्थपादाय नमः पादौ पूजयामि ॐ बलाय नमः जङ्घे पूजयामि ॐ बलाय नमः जङ्घे पूजयामि ॐ आधारभूताय नमः जानवे पूजयामि ॐ आधारभूताय नमः जानवे पूजयामि ॐ विश्वप्रपूजिताय नमः गुरु पूजयामि ॐ विश्वप्रपूजिताय नमः गुरु पूजयामि ॐ जितेन्द्रियाय नमः गुह्यं पूजयामि ॐ जितेन्द्रियाय नमः गुह्यं पूजयामि ॐ चितप्रज्ञाय नमः अटिं पूजयामि ॐ चितप्रज्ञाय नमः अटिं पूजयामि ॐ विदासनाय नमः उदरं पूजयामि ॐ विदासनाय नमः उदरं पूजयामि ॐ विशालवक्षाय नमः वक्षस्थलं पूजयामि ॐ विशालवक्षाय नमः वक्षस्थलं पूजयामि ॐ शुद्धहृदयाय नमः हृदयं पूजयामि ॐ शुद्धहृदयाय नमः हृदयं पूजयामि ॐ शुद्धहृदयाय नमः हृदयं पूजयामि ॐ शिष्यवत्सलाय नमः तनौ पूजयामि ॐ शिष्यवत्सलाय नमः तनौ पूजयामि ॐ आत्मोद्धारकाय नमः भुजौ पूजयामि ॐ आत्मोद्धारकाय नमः भुजौ पूजयामि ॐ आत्मोद्धारकाय नमः भुजौ पूजयामि ॐ दानहस्ताय नमः हस्तौ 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 पूजयामि ॐ दानहस्ताय नमः
हस्तौ पूजयामि ओम कंबुकंठाय नमः कंठं पूजयामि ओम कंबुकंठाय नमः कंठं पूजयामि ओम कंबुकंठाय नमः कंठं पूजयामि ओम प्रसन्नवदनाय नमः मुखं पूजयामि ओम प्रसन्नवदनाय नमः मुखं पूजयामि ओम प्रसन्नवदनाय नमः मुखं पूजयामि ओम मृदभाषणाय नमः जिह्वां पूजयामि ओम मृदभाषणाय नमः जिह्वां पूजयामि ओम मृदभाषणाय नमः जिह्वां पूजयामि ओम कर्णाजलनिधये नमः नेत्रे पूजयामि ओम कर्णाजलनिधये नमः नेत्रे पूजयामि ओम कर्णाजलनिधये नमः नेत्रे पूजयामि ओम शास्त्रानुसारिणे नमः कर्णौ पूजयामि ओम शास्त्रानुसारिणे नमः कर्णौ पूजयामि ओम शास्त्रानुसारिणे नमः कर्णौ पूजयामि ओम सर्वज्ञाय नमः सर्वाण्यंगानि पूजयामि ओम सर्वज्ञाय नमः सर्वाण्यंगानि पूजयामि ओम सर्वज्ञाय नमः सर्वाण्यंगानि पूजयामि सदा सत्स्वरूपं चिदानन्दकन्दं जगत्थं भवत्सारसंहारहेतुं स्वभक्तेच्छया मानुषं दर्शयन्तं नमामीश्वरं सद्गुरुं सायिनाथं सदा सत्स्वरूपं चिदानन्दकन्दं जगत्थं भवत्सारसंहारहेतुं स्वभक्तेच्छया मानुषं दर्शयन्तं नमामीश्वरं सद्गुरुं सायिनाथं सदा सत्स्वरूपं चिदानन्दकन्दं जगत्थं भवत्सारसंहारहेतुं स्वभक्तेच्छया मानुषं दर्शयन्तं नमामीश्वरं सद्गुरुं सायिनाथं भवद्भानविध्वंसमर्तण्डमीड्यं मनोभागतीतं मुनिध्यानगम्यं जगद्व्यापकं निर्मलं निर्गुणं त्वां नमामीश्वरं सद्गुरुं सायिनाथं भवाम्भोरिमग्नाचितानां जनानां स्वपादाश्रितानां स्वभक्तिप्रियाणां समुत्थारणार्थं कलौ सम्भवन्तं नमामीश्वरं सद्गुरुं सायिनाथं सदा निम्बवृक्षस्य मूलादिवासात् सुधात्राविणं तिक्तमप्यप्रियन्तं करुं कल्पवृक्षादिकं साधयन्तं नमामीश्वरं सद्गुरुं सायिनाथं सदा कल्पवृक्षस्य दक्ष्यादिमूले भवद्भावबुद्ध्या सपर्यादिदेवां गुणां कुर्वतां भुक्तिमुक्तिप्रदन्तं नमामीश्वरं सद्गुरुं सायिनाथम् अनेकासुरातर्क्यलीलाविलासैः समाविष्टुदेशानभासत्प्रभावम् अहं भावहीनं प्रसन्नात्मभावं नमामीश्वरं सद्गुरुं सायिनाथं तदा मित्रमाराममेवाभिरामं तदा सज्जनैः संस्तुतं सन्नमध्ये जनामोदं भक्तभद्रप्रदन्तं नमामीश्वरं सद्गुरुं सायिनाथं श्रीसायीशकृपाविधेयशिलनृणां सर्वार्थसिद्धिप्रदा युष्मत्पादरजप्रभावमतुलं घाताभिभक्ताक्षमः तद्भक्त्याचरणं कृताञ्जलिकृतः सम्प्रापितोऽस्ति प्रभो श्रीमत्सायि परेशपादकमला नान्यच्छरण्यं मम सायिरूपधरराघवोत्तमं भक्तकामविभुतद्रुमं प्रभुं माययोपहतचित्तशुद्धये चिन्तयाम्यहमहर्निशं मुदा शरत्सुधां सुप्रतिमप्रकाशं कृपालपत्रं तव सायिनाथ स्वदीयपादाभ्यसमाश्रितानां स्वस्थायया पापमपहस्रमति उपासना दैवरसायिनाथ तवैर्मयोपासनास्तु तत्त्वं तमेन्मनो मे तव पादयुग्मे भृङ्गो यदाब्जे मकरन्दरुद्धा कटिहाभ्यकल्पयन् मुखं किमस्यकौ बाहु कावोरूपालावुच्येते यत्पुरुषं विरधुं कटिहाभ्यकल्पयन् मुखं किमस्यकौ बाहु कावोरूपालावुच्येते यत्पुरुषं विरधुः कटिहाभ्यकल्पयन् मुखं किमस्यकौ बाहु
ऊरुबालाविच्छेदे सहस्रगृहैर्दीयेनारङ्घैर्सुगन्धितम् आश्रेय सर्वदेवानां लोकोऽयं प्रतिष्ठिताम् श्रीसद्गुरुपरब्रह्मणे नमः रूपमध्यापयामि ब्राह्मणोऽस्त्यमुखमासी बाहुराजन्यक्षरः गोरुतरस्य द्वैष्यः पाध्यात्मिकशूद्रो अजायता ब्राह्मणोऽस्त्यमुखमासी बाहुराजन्यक्षरः गोरुतरस्य द्वैष्यः पाध्यात्मिकशूद्रो अजायता ज्ञानज्योतिस्वरूपत्वम् आत्मज्ञानप्रदायकम् कृतवत्यासुतनीपम् तस्यापि श्रीगुरुप्रभो श्रीसद्गुरुपरब्रह्मणे नमः दीपं दर्शयामि। चन्द्रमा मनसो सूर्यो अजायता मुखादिश्च प्राणाद्वायुरजायता चन्द्रमा मनसो जातः चक्षो सूर्यो अजायता मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायता चन्द्रमा मनसो जातः चक्षो सूर्यो अजायता मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायता पक्वान्नं सत्सङ्गभक्ष्यानि पक्वान्नं पञ्चभक्ष्यानि गोकुलं पुष्पयुतं देशं प्रियं तथा दृश्यं गुरुप्राणवल्लभः श्रीसद्गुरुपरब्रह्मणे नमः नैवेद्यं समर्पयामि। अंतरिक्षं शीर्ष्णोद्यौ समवर्तता पद्भ्यां भूमिर्दिशस्त्रोत्रात् तथा लोकागुम् अकल्पयन् नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तता पद्भ्यां भूमिर्दिशस्त्रोत्रात् तथा लोकागुम् अकल्पयन् नाभ्या आसीदन्तरिक्षं शीर्ष्णोद्यौ समवर्तता पद्भ्यां भूमिर्दिशस्त्रोत्रात् तथा लोकागुम् अकल्पयन् पूर्वीपरैस्तकर्पूरैर्नगवल्लीरयुक्तं मुक्ताचूर्णसमायुक्तं ताम्बूलं मधुक्षितां श्रीसद्गुरुपरब्रह्मणे नमः ताम्बूलं समर्पयामि। हस्तास्यासंपर्षयः त्रिस्तत्तसमिधः कृताः देवाय यज्ञं तन्वाना अबद्धं पुरुषं पशुं हस्तास्यासंपर्षयः त्रिस्तत्तसमिधः कृताः देवाय यज्ञं तन्वाना अबद्धं पुरुषं पशुं दत्तास्यासंपर्षयः त्रिस्तत्तसमिधः कृताः देवाय यज्ञं तन्वाना अबद्धं पुरुषं पशुं नीराजनमिदं ज्ञानदीपका सद्गुणाकरा पूरयित्वा मनोवाञ्छां श्रीगुरुभजनप्रिय मङ्गलं ज्ञानसम्पन्ना मङ्गलं सुजनप्रिय मङ्गलं जगदुद्धारा मङ्गलं देशिकोत्तम श्रीसद्गुरुपरब्रह्मणे नमः नीराजनं समर्पयामि। श्रीसद्गुरुपरब्रह्मणे नमः नीराजनं समर्पयामि। श्रीसद्गुरुपरब्रह्मणे नमः नीराजनं समर्पयामि। नीराजनानन्तरमासन्निधिं समर्पयामि। नामानि कृत्वा अधिपदनिरास्ते वातापुरस्वाद्यन्ताजहार चक्रप्रविद्वान्द्रविधस्य तत्रः तामेवं विद्वानमृताय भवति नान्यः पन्थायनाय विद्यते वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमवस्त्रपारे सर्वाणि रूपाणि विदित्यधीरः नामानि कृत्वा अधिपदनिरास्ते वातापुरस्वाद्यन्ताजहार चक्रप्रविद्वान्द्रविधस्य तत्रः तामेवं विद्वानमृताय भवति नान्यः पन्थायनाय विद्यते
श्रद्धाभक्त्या अक्षतैश्च त्वत्पद्मफलितं गुरो मया चितं मन्त्रपुष्पं श्रीगुरुशिष्यवत्सला श्रीसद्गुरुपरब्रह्मणे नमः सुवर्णमन्त्रपुष्पं समर्पयामि। नमः प्रसन्नवदन नमः कारुण्यसागर नमः कर्मफलत्यागि नमः पापनिकृन्तन नमः प्रसन्नवदन नमः कारुण्यसागर नमः कर्मफलत्यागि नमः पापनिकृन्तन नमः प्रसन्नवदन नमः कारुण्यसागर नमः कर्मफलत्यागि नमः पापनिकृन्तन श्रीसद्गुरुपरब्रह्मणे नमः नमः सप्रविष्टनमस्कारान् समर्पयामि। नमो समन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोर्वाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिविधारिणे नमः। नमो समन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोर्वाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिविधारिणे नमः। नमो समन्ताय सहस्रमूर्तये सहस्रपादाक्षिशिरोर्वाहवे सहस्रनाम्ने पुरुषाय शाश्वते सहस्रकोटिविधारिणे नमः। श्रीसद्गुरुपरब्रह्मणे नमः। आत्मरत्ननमस्कारान् समर्पयामि। त्वमेव माता रचिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव त्वमेव माता रचिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव त्वमेव माता रचिता त्वमेव त्वमेव बन्धुश्च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देवदेव। श्रीसद्गुरुपरब्रह्मणे नमः। आत्मसमर्पणं समर्पयामि। श्रीसद्गुरुपरब्रह्मणे नमः। आत्मसमर्पणं समर्पयामि। श्रीसद्गुरुपरब्रह्मणे नमः। आत्मसमर्पणं समर्पयामि। श्रीसद्गुरुपरब्रह्मणे नमः। चक्रमाच्छादयामि। श्रीसद्गुरुपरब्रह्मणे नमः। श्यामं नीजयामि। श्रीसद्गुरुपरब्रह्मणे नमः। नृत्यं दर्शयामि। श्रीसद्गुरुपरब्रह्मणे नमः। अश्वानं श्रीसद्गुरुपरब्रह्मणे नमः। गयानारोहयामि। श्रीसद्गुरुपरब्रह्मणे नमः। समर्पयामि। देवोपचार शक्त्युपचार भक्त्युपचार पूजां समर्पयामि। सर्वं श्रीगणेशार्पणमस्तु।